हरि ओम श्री गुरुभ्यो नमः। भगवद्गीता तृतीयोऽध्यायः श्लोकं 31। ये मे मतमिदं नित्यं, ये मे मतमिदं नित्यं, अनुतिष्ठन्ति मानवाः, अनुतिष्ठन्ति मानवाः, श्रद्धावन्तो न सूयन्तः, श्रद्धावन्तो न सूयन्तः, मुच्यन्ते तेऽपि कर्मभिः, मुच्यन्ते तेऽपि कर्मभिः। ये मे मतमिदं नित्यम्, अनुतिष्ठन्ति मानवाः, ये मे मतमिदं नित्यम्, अनुतिष्ठन्ति मानवाः, श्रद्धावन्तो न सूयन्तः, मुच्यन्ते तेऽपि कर्मभिः, श्रद्धावन्तो न सूयन्तः, मुच्यन्ते तेऽपि कर्मभिः। ये मे मतमिदं नित्यम्, अनुतिष्ठन्ति मानवाः, श्रद्धावन्तो न सूयन्तः, मुच्यन्ते तेऽपि कर्मभिः।